प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्भुजं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं प्रदास्तमं नवमं भालचन्द्रं च दशमं विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिजन्यपठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं ब्रह्मम् ॐ वक्रतुण्डं महाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। ॐ नमो विघ्नराजाय सर्वसौख्यप्रदायिने दुष्टारिष्टविनाशाय परमाय परमात्मने लम्बोदरं महावीर्यं नागयज्ञोपसंहितम् अर्धचन्द्रधरं देवं विघ्नं व्यूढविनाशनं सर्वसिद्धिप्रदोषित्वं सिद्धिबुद्धिप्रदो भवः चिन्तितार्थप्रदस्त्वं हि शरणं मोदकप्रियः सिन्दूरारुणवस्त्रैश्च पूजितो वरदायकः सुमुखयेत्येकदन्तस्य कपिलो गजकर्णकः लम्बोदरस्य विकटो केतुक्षणाध्यक्षो भालचन्द्रो गजाननः वक्रतुण्डः सूर्यकर्णो हेरम्बस्कन्धपूर्वजः क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मथकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियाम्। कमले कमलायताक्षि श्रीविष्णुरुक्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मीं प्रसीद सततं नमतां शरणं।